तथा वरप्रसादेन लक्ष्मीकान्तं वदाम्यहं। नारायणोद्भवो देवश्चक्रमध्ये च कर्मणा तथा वरप्रसादेन लक्ष्मीकान्तं वदाम्यहं। कृष्णे शिलातले यत्र सूक्ष्मं चक्रं च दृश्यते सौभाग्यं सन्ततिं धत्ते सर्वसौख्यं ददाति च। वासुदेवस्य चिह्नानि दृष्ट्वा पापैः प्रमुच्यते। श्रीधरः सुकरे वामे हरिद्वर्णस्तु दृश्यते। वाराहरूपिणं देवं कूर्माङ्गैरपि चिह्नितं। गोपदं तत्र दृश्येत वाराहं वामनं तथा। पीतवर्णं तु देवानां रक्तवर्णं भयावहं। नारसिंहो भवेद्देवो मोक्षदं च प्रकीर्तितं। शङ्खचक्रगदाकूर्मा शङ्खो यत्र प्रदृश्यते। शङ्खवर्णस्य देवानां वामे देवस्य लक्षणं। दामोदरं तथा स्थूलं।